नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 32तमः श्लोकः अहमत्र पठामि। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम्। अथ श्लोकस्य पदच्छेदः। यदृच्छया च उपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धम् ईदृशम्। अथ श्लोकस्य अस्य अन्वयः। हे पार्थ, यदृच्छया उपपन्नम् अपावृतं स्वर्गद्वारं च ईदृशं युद्धं ये क्षत्रियाः लभन्ते ते सुखिनः। अनन्तरं श्लोकस्य अस्य सारांशः भवन्तः शृण्वन्तु। यादृश्चिकतया समापन्नं स्वर्गप्राप्तेः हेतुभूतं च ईदृशं धर्मयुद्धं भाग्यवन्तारः क्षत्रियाः एव लभन्ते। स्वधर्मकर्मणि दत्तश्रद्धाः धर्मरक्षकाश्च क्षत्रियाः धर्मयुद्धम् अपावृतं द्विलोकवादायनमिति मन्यन्ते। धन्यवादः।